वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यो नमः। शुद्धिकौमुदी वर्गस्य चतुर्थं सत्रम् इदम् अस्ति। वयं केषाञ्चित् शब्दानां साधुत्वविषये चिन्तनं कुर्वन्तः आस्म। रूपद्वयं यद्दर्शितमस्ति तत्र शुद्धं रूपं किम् इति पश्यन्तः आस्म। तस्यामेव व्यवस्थायाम् इदानीम् अग्रिमः शब्दः शुद्धिकौमुदी ग्रन्थस्य परिष्कृतस्य परिवर्धितस्य च संस्करणस्य 14 पृष्ठे एषः शब्दः अस्ति। प्रथममुद्रणं चेत् कदाचित् पृष्ठसङ्ख्यायां परिवर्तनं भवितुमर्हति, अन्यथापि कृपया श्रूयताम्। मध्यान्तरशब्दस्य अनन्तरमस्ति उच्चाटनम् उच्चाटनम्। रूपद्वयं दर्शितमस्ति। प्रथमम् अस्ति उच्चाटनम्, अनन्तरमस्ति उच्चाटनम्। अनयोर्मध्ये द्वितीयम् उच्चाटनम् इत्येव रूपं शुद्धम्। एतस्य शब्दस्य प्रयोगः बहुषु प्रसङ्गेषु क्रियते। भूतोच्चाटनं क्रियते इति केचन वदन्ति। अत्रापि भूतोच्चाटनम्। ग्रन्थकारः लिखति उदुपसर्गपूर्वकस्य उत् इति उपसर्गपूर्वकस्य भेदनार्थकस्य ण्यन्तस्य चटधातोः ल्युटि उच्चाटनम् इति रूपम्। चटधातुः अस्ति चटति इति लट्लकारे, तदेव निजन्ते चाटयति इति रूपं भवति। तस्य चाटयति इत्यस्य ल्युटि उच्चाटनम् इति रूपं सिद्धं भवति। चटधातुः चवर्गप्रथमादिः चट इति, न तु चवर्गद्वितीयादिः छ छट इति नास्ति। तस्मात् कारणात् उच्चाटनम् इति अशुद्धम्, उच्चाटनम् इत्येव शुद्धं रूपम्। अग्रिमः शब्दः अस्ति उच्छिष्टम् उच्छिष्टम्। अत्रापि उत् उपसर्गपूर्वकस्य उदुपसर्गपूर्वकस्य असर्वोपयोगार्थकस्य शिषधातोः क्तप्रत्यये सति उच्छिष्टम् इति रूपम्। उत् शिष्टम् इति स्थिते श्चुत्वेन तकारस्य चकारः भवति। ततः षष्ठोटि इति सूत्रेण शकारस्य छकारः भवति। तस्मात् उच्छिष्टम् इति रूपं सिद्धं भवति। शकारस्य छकारः यः भवति सः चवर्गद्वितीयः, छ चवर्गद्वितीयः, न तु चवर्गप्रथमः। अतः उच्छिष्टम् इत्येव शुद्धम्। शब्दद्वये वयं भ्रमम् अनुभवामः। उच्चाटनम् इति वदामः, तथैव उच्छिष्टम् इति वदामः। तत्र ग्रन्थकारः विशेषतया स्मारयन् अस्ति, पूर्वतनशब्दे तु उच्चाटनम्, अत्र तु उच्छिष्टम् इति उच्चारणं करणीयम्। अनन्तरमस्ति
कलियुगः कलियुगम् शब्दद्वयं दर्शितम् अस्ति। अस्य बहुधा प्रयोगः भवति। इदानीं कलियुगः अस्ति, कलियुगे विज्ञानं प्रधानमस्ति, अतः एषः युगः विज्ञानयुगः इत्येवं केचन प्रयोगं कुर्वन्ति। किन्तु अत्र दोषः अस्ति, युगः न युगम् इति नपुंसकलिङ्गशब्दः अपेक्षितः। कृतद्वापरादिबोधकः युगशब्दः। कृतयुगं तदेव सत्ययुगम्, अनन्तरं त्रेतायुगं, द्वापरयुगं, कलियुगम् इति चत्वारि युगानि सन्ति। अतः कृतद्वापरादिबोधकः युगशब्दः तु नपुंसके एव, न तु पुंसि। अतः इदं विज्ञानमस्ति, इदं युगमस्ति, विज्ञानयुगम् विनोदार्थं वदामः। इदानीं तु युगमस्ति सङ्गणकयुगम् इति वदन्ति स्म। अतः अग्रे आगत्य इदानीं वदन्ति इदमस्ति आन्लैन् युगम् इति वदन्ति। यथा कथमपि भवतु, युगम् इति नपुंसकलिङ्गशब्दस्य प्रयोगः करणीयः अस्मिन् अर्थे। तर्हि प्रश्नः भवति, युगः इति रूपं न भवति किम् इति यदि पृच्छ्यते, युगः इति शब्दोऽपि अस्ति, किन्तु अर्थः अयं न। हलाद्यर्थे, हलं कर्षणसाधनं यस्य उपयोगं कृत्वा कृषिकः क्षेत्रं कर्षति तद् हलम् अस्ति, तस्मिन्नर्थेऽपि अस्ति, अथवा तादृशसाधनं। विशिष्य शकटस्य एकम् अङ्गं भवति युगः। शकटस्य अग्रभागे तिर्यग्रूपेण कश्चन महान् दण्डरूपः कश्चन भागः स्थाप्यते। यत्र वृषभयोः बन्धनं क्रियते सः उच्यते युगः। पुल्लिङ्गशब्दः सः अस्ति। पंचतन्त्रकथायाम् एषः प्रसङ्गः अस्ति। सः वणिक् स्वीयं शकटं नयन्नासीत्। यमुनातीरे कुत्रचित् पङ्के पतितः एकः वृषभः युगभङ्गं विधाय तत्रैव निशसाद इति विष्णुशर्मा लिखति। युगभङ्गं विधाय नाम शकटस्य यः सः भागः अस्ति, युगनामकः भागः अस्ति, तस्य भञ्जनं कृत्वा सः तत्रैव पतितः। तर्हि युगः इति पुल्लिङ्गशब्दोऽपि अस्ति, किन्तु तस्य अर्थः एषः न, कलियुगम् इत्यादि अर्थः नास्ति। अत्र तु युगम् इति नपुंसकलिङ्गशब्दः एव प्रयोक्तव्यः। अतः ग्रन्थकारः लिखति, हलाद्यर्थे सः पुंसि। कोशो यथा यानाद्यङ्गे युगः पुंसि युगं युग्मे कृतादिषु। सो युग्मं तस्मिन् अर्थेपि युगशब्दस्य अस्ति, युगशब्दः अस्ति, किन्तु तत्र सर्वत्र तु नपुंसकलिङ्गशब्दः एव। प्रयोगो यथा, प्रयोगः दर्शितः अस्ति। घोरं कलियुगं स्मृतम् इति ब्राह्मपुराणे कुत्रापि अस्ति, सः प्रयोगः दर्शितः अस्ति। इदं तु स्मरामः। वयं सामान्यतः युगं कालसम्बन्धे एतस्य शब्दस्य प्रयोगं कुर्मः, अतः युगम् इति नपुंसकलिङ्गशब्दस्य प्रयोगमेव कुर्मः। अनन्तरः शब्दः अस्ति दोषाणि दोषाः। अस्माकं सम्भाषणमध्ये बहवः दोषाः सम्भवन्ति, वयं जानीमः। किन्तु भाषणसमये वयं वदामः, मम भाषणे
कानि दोषाणि आसन् इति कदाचित् प्रश्नं पृच्छेम, दोषाणि इति वदेम, किन्तु तथा न भवति। दोषाः इति दोषशब्दः पुल्लिङ्गः अस्ति। दोषशब्दः पुंसि एव, नपुंसकप्रयोगः तु भ्रान्त्या। तर्हि पुल्लिङ्गे एव इत्यत्र प्रामाण्यं किं? प्रामाणिकः प्रयोगः अस्ति वा इति पृच्छ्यते चेत् तं हिनस्ति दोषः इति किरातार्जुनीयस्य एकः प्रयोगः दर्शितः अस्ति। तथैव रसापकर्षकाः दोषाः इति साहित्यदर्पणे विश्वनाथः लिखति। तत्र काव्यस्य लक्षणं वदति, पुनः रसानां लक्षणं वदति। रसानाम् अपकर्षणं ये कुर्वन्ति ते दोषाः, रसापकर्षकाः दोषाः इति सः लिखितवान् अस्ति। तथैव आयुर्वेदशास्त्रेपि वातः पित्तः कफश्चेति त्रयो दोषाः समागताः इति भावप्रकाशे प्रयोगः कृतः अस्ति। एवं विशिष्य त्रीणि उदाहरणानि दर्शितवान् अस्ति ग्रन्थकारः। तथैव प्रसिद्धं सुभाषितमपि अस्ति, षड्दोषा पुरुषेणेह हातव्या भूतिमिच्छत, निद्रा तन्द्रा भयं क्रोधः आलस्यं दीर्घसूत्रता। एतदपि वयं जानीमः एव। अतः अत्र सर्वत्रापि दोषशब्दः पुल्लिङ्गत्वेन प्रयुक्तः अस्ति। अतः अस्माभिः दोषः दोषाः इत्येव प्रयोगः करणीयः। अनन्तरमस्ति तालुः तालु, रूपद्वयं दर्शितमस्ति। तालुः विसर्गसहितं रूपं, तालु इति विसर्गरहितं रूपम्। अस्माकं मुखे वर्णोत्पत्तिस्थानानि यानि सन्ति तेषु अन्यतमं स्थानमस्ति तालु इत्येतत्। एषः शब्दः अस्ति नपुंसकलिङ्गः शब्दः, अतः तालु इति वक्तव्यम्। तालु शब्दः न हि पुंसि अपितु नपुंसके। नपुंसके स्वमोर्नपुंसकात् इति सूत्रेण सुलोपः भवति, तालु इत्येव शिष्यते। अतः न विसर्गश्रवणम्। कोशप्रामाण्यं यथा तालु च काकुदम् इति अमरः। प्रयोगोऽपि दर्शितः अस्ति, प्रयोगो यथा मुखतस्तालु निर्भिन्नम् इति भागवते कुत्रापि अस्ति इति कश्चन प्रयोगः अपि दर्शितः अस्ति। अतः वयं व्यवहारे यथा जानु इति नपुंसकलिङ्गे प्रयोगं कुर्मः, तद्वदेव तालु इति नपुंसकलिङ्गे एव प्रयोगं कुर्मः। अनन्तरः शब्दः अस्ति साम्राट् सम्राट्। प्रथमं साम्राट् इति उक्तमस्ति, सकारस्य अनन्तरम् आ इति दीर्घः उच्चारितः अस्ति। द्वितीयमस्ति सम्राट्, ह्रस्वस्य अकारस्य उच्चारणं कृतमस्ति। अनयोर्मध्ये द्वितीयं रूपं सम्राट् इति रूपमेव शुद्धं, किन्तु प्रायः सर्वासु मातृभाषासु साम्राट् इति प्रयोगः क्रियते। जकारान्तस्य सम्राज् शब्दस्य प्रथमैकवचनान्तं रूपं सम्राट् इति रूपं। सम्राट्, सम्राजौ, सम्राजः इति रूपाणि भवन्ति। तत्र सम्राट् इत्यत्र
सकारोत्तरम् आकारः नास्ति, अपि तु अकारः एव। सम्यक् राजते इत्यर्थे राजृ दीप्तौ धातुः अनन्तरं क्विप् प्रत्ययः, तेन सम्राज् इति प्रातिपदिकं सिद्धं भवति। प्रथमा विभक्ति एकवचनं तु सम्राट् इति रूपम्। कोशो यथा शास्ति यश्चाज्ञया राज्ञः सः सम्राट् इति अमरकोशे दर्शितम् अस्ति। प्रयोगो यथा, एतत्तु अत्यन्तं प्रसिद्धः प्रयोगः। रघुवंशमहाकाव्ये द्वितीय सर्गे दिलीपमहाराजः नन्दिन्याः सेवां करोति, समाराधनं करोति वसिष्ठस्य आज्ञया। कथं कृतवान् इत्यत्र कालिदासः लिखति, आस्वादवद्भिः कवलैस्तृणानां खण्डूयनैर्दंशनिवारणैश्च अव्याहतैः स्वैरगतैः सतस्याः सम्राट् समाराधन तत्परोऽभूत्। अत्र कालिदासः अपि सम्राट् समाराधन तत्परः अभूत् इति लिखितवान् अस्ति। एवं प्रयोगः अपि दर्शितः अस्ति। अतः सम्राट् इत्येव शुद्धं रूपं, न तु साम्राट्। अग्रिमः शब्दः अस्ति फलितकेशः पलितकेशः। गच्छता कालेन अस्माकं केशाः श्वेतवर्णाः भवन्ति। केशाः वा श्मश्रूणि वा श्वेतवर्णानि भवन्ति कदाचित्। तदा केशाः फलिताः इति केचन वदन्ति, न, केशाः पलिताः भवन्ति। अतः फलितकेशः इति शब्दः अशुद्धः, पलितकेशः इति शब्दः एव शुद्धः। वार्धके येषां केशाः श्वेताः भवन्ति ते उच्यन्ते पलितकेशाः इति, न तु फलितकेशाः, पलितकेशाः इति। पलितः इत्यत्र पकारः अल्पप्राणः, न तु महाप्राणः। महाप्राणेन फकारेण युक्तस्य फलितशब्दस्य फलयुक्ततादयः अर्थाः। इत्युक्ते फलितशब्दः न भवति वा इति पृच्छति चेत् अस्ति, सोऽपि शब्दः। वृक्षः फलितः भवति इति वक्तुं शक्नुमः। फलानि अत्र सञ्जातानि इत्यर्थे वृक्षः फलितः इति वक्तुं शक्यते, किन्तु ते च अर्थाः अत्र न विवक्षिताः। पित्तं च केशं पचति फलितं तेन जायते इति वदति आयुर्वेदः। पित्तं किं करोति इति चेत् पित्तरूपः दोषः। सः किं करोति इति चेत् अस्माकं केशं पचति, तस्मात् कारणात् फलितं जायते इति आयुर्वेदः वदति। अमरकोशः वदति फलितं जरसा शौक्ल्यं केशादौ इति। प्रयोगः मया स्मर्यते। शङ्करभगवत्पादाः भजगोविन्दस्तोत्रे लिखन्ति, अंगं गलितं फलितं मुण्डं दशनविहीनं जातं तुण्डं वृद्धो याति गृहीत्वा दण्डं तदपि न मुञ्चति आशापिण्डम्। अस्मिन्नपि श्लोके फलितं मुण्डं, फलितम् इत्येव प्रयोगः कृतः अस्ति। प्रयोगः स्मर्तव्यः। अतः फलितकेशः इति प्रयोगः, न तु फलितकेशः इति। अनन्तरम् अस्ति पारितोषकं पारितोषिकम्
रूपद्वयमस्ति। अनयोर्मध्येपि द्वितीयं रूपं पारितोषिकम् इत्येतदेव शुद्धम्। शुद्धिकौमुदीकारः लिखति सन्तोषेण तोषणाय वा यत् दीयते तत् पारितोषिकम्। तत्र शकारोत्तरम् इकारः श्रूयते। इकाररहितं रूपम् असाधु। परितोषः प्रयोजनम् अस्य इति ठञ् प्रत्ययः प्रयोजनम् इति सूत्रेण। ठस्य इक् आदेशः ठस्येकः इति सूत्रेण। तस्मात् प्रत्ययाङ्गभूतः इकारः श्रूयते एव। अतः पारितोषिकम् इत्येव शुद्धं रूपम्। अस्माभिः तथैव प्रयोगः करणीयः। पारितोषकम् इति न वक्तव्यं, पारितोषिकम् इत्येव वक्तव्यम्। अनन्तरमस्ति षोडशे पृष्ठे, पृष्ठसङ्ख्या 16। प्रथमः शब्दः अस्ति पित्थं पित्तम्। अत्र पित्तं द्वितीयवारं यद् उच्चारितमस्ति तदेव शुद्धम्। त्रिदोषेषु अन्यतमम् अस्ति पित्तं। पुल्लिङ्गे पूर्वं दर्शितमस्ति वातः पित्तः कफः इति। अत्र पित्तम् इत्युक्तमस्ति। अस्तु नाम त्रिदोषेषु अन्यतमम् अस्ति पित्तं। तत्र तकारद्वयं श्रूयते। पित्तं तकारद्वयं तु श्रूयते। उभयोः अपि तकारयोः अल्पप्राणता एव। एकस्य महाप्राणता इति तु भ्रान्तिः। तर्हि पित्तम् अथवा पित्तः इति शब्दः कथं निष्पन्नः इति चेत् अपीदीयते प्रकृतावस्थया रक्ष्यते इति अर्थे अपि इति उपसर्गः अनन्तरं देङ् पालने इति धातुः तस्य कृतप्रत्ययः। तर्हि अपित्त इति रूपं भवेत् खलु इति प्रश्नं पृच्छामश्चेत् अकारस्य लोपः भवति। विकृतावस्थया नाश्यते शरीरम् इति अन्यस्मिन् अर्थे अपि उपसर्गपूर्वकस्य दो अवखण्डने धातोः तः इति प्रत्ययः भवति चेदपि पित्तम् इति रूपं सिद्ध्यति इति अन्या अपि व्युत्पत्तिः दर्शिता अस्ति। यथा कथमपि भवतु उभयत्रापि अपेः अल्लोपः। अपीति यद्यपि भवति आरम्भे, किन्तु अपि इत्यत्र यः अकारः अस्ति अकारस्य लोपः भवति, तकारस्य द्वित्वं भवति। अतः पित्तः अथवा पित्तम् इत्येव रूपं सिद्धं भवति। अनन्तरमस्ति जञ्झावातः झञ्झावातः। प्रथमः शब्दः अस्ति जञ्झावातः, द्वितीयः शब्दः अस्ति झञ्झावातः। अत्र द्वितीयः शब्दः एव शुद्धः। झञ्झावातः इत्यत्र उभयत्रापि झकारः महाप्राणः झकारः। तन्नाम उभौ अपि महाप्राणौ। कोशेषु तथैव दर्शनात्। जकारादिः अल्पप्राणोपेतः जञ्झावातः इति शब्दः तु कोशे न दृश्यते। अतः अस्माभिः झञ्झावातः आगतः एवमेव प्रयोगः करणीयः। अग्रिमः शब्दः अस्ति जर्झरितः। झर्झरितः जर्जरितः त्रयमस्ति, सम्यक् अवधानं कर्तव्यं। प्रथमवारम् उच्यते जर्झरितः,
अनन्तरमस्ति झर्झरितः, तृतीयमस्ति जर्जरितः। एतेषु जर्जरितः इति अल्पप्राणजकारद्वयोपेतं जर्जरितः इति वा, झर्झरितः इति महाप्राणझकारद्वयोपेतं वा रूपं साधु जर्जरितः इति वदेम अथवा झर्झरितः इति वा वदेम। किन्तु एकम् अल्पप्राणम् उक्त्वा अन्यं महाप्राणं न उच्चारयेम, यथा जर्झरितम् इति उच्चारणं न कुर्याम। जर्ज इति धातुः अस्ति, झर्झ इत्यपि धातुः अस्ति, किन्तु एकस्य अल्पप्राणता अपरस्य महाप्राणता तु नास्ति। अतः वयं जर्जरितः इति वा वदेम, झर्झरितः इति वा वदेम। अग्रिमः शब्दः अस्ति शिरच्छेदः। शिरश्छेदः, प्रथमं शिरच्छेदः, अनन्तरं शिरश्छेदः। अनयोर्मध्ये शिरश्छेदः इति अनन्तरम् उच्चारितं रूपमेव साधु। किमर्थमिति चेत् शिरस् शब्दः अनन्तरं छेदः इति स्थिते सति श्चुत्वे सति शिरश्छेदः इति रूपं सिद्धं भवति। शिरस् इति शब्दः न अकारान्तः अपि तु सकारान्तः अस्ति। शिरः, शिरसि, शिरांसि इत्येवं रूपाणि भवन्ति। तस्मात् शकारश्रवणं स्यादेव। शकारलोपस्तु केनापि सूत्रेण न विहितः। अतः शिरच्छेदः इति न वक्तव्यं, शिरश्छेदः, शकारस्यापि उच्चारणं करणीयम्। अग्रिमः शब्दः अस्ति मार्ताण्डः, मार्तण्डः। मार्ताण्डः, मार्तण्डः, अत्रापि द्वितीयवारं यदुच्चारितं मार्तण्डः इति तदेव रूपं शुद्धं साधु। शकन्ध्वादिषु पररूपं वाच्यं कक्षायाम् उक्तमासीत्। शकन्धुः, कर्कन्धुः इत्यादीनि रूपाणि कथं सिद्ध्यन्ति इति उक्तमासीत्। तेन वार्तिकेन पररूपम् उक्तमस्ति। तस्मात् मार्तण्डः इति रूपम्। तन्नाम तकारोत्तरम् अकारः मार्तण्डः। परमार्ताण्डमास्यत्, पुनर्मार्ताण्डमास्यत् इत्यादिषु एतादृशाः प्रयोगाः श्रूयन्ते। मार्ताण्ड इति अस्ति खलु इति प्रश्नः भवति चेत् इत्यादिषु दीर्घः छान्दसः इति भावः। इत्युक्ते सः छान्दसः प्रयोगः, वैदिकः प्रयोगः तत्र भवितुम् अर्हति। वयं तं प्रयोगं कर्तुं नार्हामः। केचिदत्र सवर्णदीर्घम् आहुः, केचन अत्र सवर्णदीर्घसन्धिः अस्ति इति वदन्ति, किन्तु पूर्वोक्त वैदिकप्रयोगाः तेषाम् अनुकूलाः। ये अत्र सवर्णदीर्घः अस्ति, मार्तशब्दस्य अण्डशब्दस्य च सवर्णदीर्घसन्धिः भवति, अनन्तरं मार्ताण्डः इति रूपं सिद्ध्यति इति ये वदन्ति, ते तु पूर्वोक्त वैदिकप्रयोगान् अत्र उपोद्बलकरूपेण दर्शयन्ति इति एषा चर्चा सिद्धान्तकौमुद्याः तत्त्वबोधिनी व्याख्यायां कृता अस्ति। वयं तु तावत्पर्यन्तं न गच्छेम, मार्तण्ड शब्दस्य प्रयोगं कुर्याम। अनन्तरमस्ति अक्षौहिणी सेना, अक्षौहिणी सेना। अत्रापि अक्षौहिणी सेना
इति औकारसहितं रूपं यदस्ति अक्षौहिणी सेना इति तदेव रूपं शुद्धम्। अक्षाणाम् ऊहिनी अक्षौहिणी अक्षात् वाहिन्याम् उपसंख्यानम् इति वार्तिकमस्ति। तेन वार्तिकेन अत्र वृद्धिः अस्ति, अतः अक्षौहिणी इत्येव रूपम्। अक्षाणाम् इत्यस्य ऊहशब्देन समासे ततः इनौ तु अक्षौहिणी इत्येव भवति इति वदति तत्त्वबोधिनीकारः। इत्युक्ते अक्षशब्दस्य ऊहिनी शब्दस्य च सन्धिः न, अक्षशब्दः अनन्तरम् ऊहशब्दः अनन्तरं तस्य इनि प्रत्ययः इति वदन्नस्ति तत्त्वबोधिनीकारः। तथा चेत् प्रामाणिकप्रयोगे सत्येव अक्षौहिणी इत्यस्यापि साधुत्वं वक्तव्यं भवेत्, किन्तु प्रयोगास्तु सर्वत्र अक्षौहिणी इत्येव दृश्यन्ते। लोके दैनन्दिनव्यवहारे तु अक्षौहिणी इत्यस्यैव प्रयोगः वरम्। अतः वयमपि कुरुक्षेत्रे 18 अक्षौहिण्यः युद्धम् अकुर्वन् एतादृशप्रयोगान् कर्तुं शक्नुमः। अग्रिमः शब्दः अस्ति ज्योतिषिकः। ज्योतिषिकः ज्योतिषिकः प्रथमम् उच्चारणमस्ति ज्योतिषिकः। ज्योतिषिकः तत्र यकारः नास्ति, ज्योतिषिकः। द्वितीयमस्ति ज्योतिषिकः अथवा ज्योतिषिकः। अनयोर्मध्ये, एतेषां मध्ये, बहूनां मध्ये, त्रयाणां मध्ये प्रथमं यद् उच्चारितं तद् अशुद्धम्। ग्रन्थकारः लिखति ज्योतिः नाम सूर्यादिः ग्रहः, ते यत्र प्रतिपाद्यतया भवन्ति तद् शास्त्रं ज्योतिषं शास्त्रम् इति उच्यते। सूर्यादयः ग्रहाः यत्र प्रतिपाद्यन्ते तद् शास्त्रं भवति ज्योतिषं शास्त्रम् इति भवति। तत् ज्योतिषं यः अधीते वेत्ति वा सः ज्योतिषिकः। ज्योतिषं यः अधीते अथवा ज्योतिषं यः वेत्ति सः भवति ज्योतिषिकः। किमर्थमिति चेत् ज्योतिष शब्दात् ठक् प्रत्ययः। संज्ञापूर्वकः विधिः अनित्यः इति मतम् आश्रित्य वृद्धिं विकल्पेन इच्छन्ति केचन। केचन ज्योतिषिकः इति वृद्धिः विकल्पेन अस्ति, अतः ज्योतिषिकः इत्येव वदामः इति केचन वदन्ति। तदा तु ज्योतिषिकः इति रूपम्। जकारोत्तरं यकारः तु स्यादेव सर्वत्र। यकारसहितं रूपं ज्योतिषिकः इति वा ज्योतिषिक इति वा रूपं भवेत्, न तु ज्योतिषिकः इति रूपं न भवति। अतः वयं कस्मिंश्चित् ग्रामे कश्चन ज्योतिषिकः आसीत् इति वा ज्योतिषिकः आसीत् इति वा वक्तुं शक्नुमः। एवमेव प्रयोगः करणीयः। अग्रिमः शब्दः अस्ति वैयाकरणः। वैयाकरणः वैयाकरणः एतेषु अपि तृतीयं रूपं शुद्धमस्ति। तदधीते तद्वेद इति सूत्रम्। व्याकरणं यः वेत्ति अधीते वा सः भवति वैयाकरणः। वै इति उच्चारणं कुर्मः, पुनः याकरणः। तन्मध्ये अन्यस्य यकारस्य योजनं न कर्तव्यं। वैयाकरणः। व्याकरणशब्दात् अण् प्रत्ययः ऐकाररहितम् अस्ति। यकारद्वयोपेतं वा रूपम् असाधु एव। ऐकाररहितं नाम
वैयाकरण प्रथमं रूपं यदस्ति वैयाकरण वकारस्य उच्चारणम् अनन्तरं यकारस्य द्विवारम् उच्चारणमस्ति वैयाकरण इति तद् अशुद्धं। तद्वा अनन्तरं यकारद्वयोपेतं वै इति सम्यगेव उच्चारणं कृतमस्ति वै याकरणं यकारस्य द्विवारं वैयाकरणम् एतदपि असाधु। तर्हि साधुरूपमस्ति वैयाकरणः इति रूपम्। यकारद्वयोपेतं वा रूपम् असाधु एव। अग्रिमः शब्दः अस्ति जनार्दनः। शुद्धं रूपमस्ति जनार्दनः। एतस्य ग्रन्थस्य लेखकः अस्ति जनार्दन हेगडे, किन्तु बहवः तं जनार्दन हेगडे इत्येव मन्यन्ते। जनार्दन इत्येव आह्वानं कुर्वन्ति। सः खेदेन मध्ये मध्ये वदति नाहं जनार्दनः अपि तु अहमस्मि जनार्दनः। सः वदति जनैः अर्ध्यते याच्यते इति जनार्दनः। भगवान् विष्णुः यः अस्ति सः जनैः पुनः पुनः याच्यते, अतः जनैः अर्ध्यते नाम याच्यते इति जनार्दनः। अन्याः अपि व्युत्पत्तयः सन्ति इति एतस्य पदस्य। जनम् अर्दयति नाम पीडयति इति जनार्दनः इत्यपि व्युत्पत्तिः अस्ति। इत्युक्ते यद्यद् पापं कृतवन्तः सन्ति जनाः तदनुसृत्य सः पीडयति, अतः सः जनार्दनः, तथा व्युत्पत्तिरपि अस्ति। सर्वत्रापि धातुः तु अर्ध एव, अर्धगतौ याचने च इति। यश्च अल्पप्राणदकारोपेतः, अर्ध इति अल्पप्राणदकारोपेतः अस्ति, न तु धकारोपेतः। अतः महाप्राणोच्चारणं दोषाय एव। अतः अस्य ग्रन्थस्य लेखकः अस्ति जनार्दन महोदयः। अग्रिमः शब्दः अस्ति पौर्णिमा पूर्णिमा। पौर्णिमा पूर्णिमा। अत्र पूर्णिमा इति साधुरूपम् अस्ति। यस्यां तिथौ चन्द्रमण्डलं 15 अपि कलाभिः पूर्णं भवति सा तिथिः उच्यते पूर्णिमा इति। पूर्णं चन्द्रस्य पूर्णं तेन निर्वृत्ता इत्यर्थे इमप्। अत्र वृद्धेः प्रसक्तिः नास्ति, किन्तु एतस्मिन् अर्थे एव पौर्णमासी पौर्णमी इत्येतौ शब्दौ अपि स्तः। पौर्णमासी इति शब्दः अस्ति, पौर्णमी इत्यपि शब्दः अस्ति, पूर्णिमा इत्यपि शब्दः अस्ति, किन्तु पौर्णिमा इति रूपं तु शुद्धं रूपं कुत्रापि न दृष्टम्। अतः वयं तु पूर्णिमा शब्दस्यैव अधिकम् उपयोगं कुर्मः। अग्रिमः शब्दः अस्ति सिन्धूरं। शुद्धं रूपमस्ति सिन्दूरं। सिन्दूरं दकारः अल्पप्राणः। स्यन्दू प्रस्रवणे इति धातुः, तस्य धातोः ऊरन् प्रत्यये सति संप्रसारणे च सिन्दूर शब्दः सिद्धः भवति। अत्र दकारः अल्पप्राणः न तु महाप्राणः। तथा हि कोशः सिन्दूरस्तरुभेदे स्यात् सिन्दूरं रक्तचूर्णके। अत्र अल्पप्राण दकारोपेतं रूपमेव प्रयुक्तमस्ति। अन्यत्रापि वयं सिन्दूर शब्दस्य प्रयोगं जानीमः एव। ललिता सहस्रनाम्नः ध्यानश्लोके सिन्दूरारुण विग्रहां त्रिनयनाम् इत्यादि प्रकारेण सिन्दूर शब्दस्य प्रयोगः अस्ति। अतः कथमपि भवतु सिन्दूर शब्दः
अल्पप्राणदकारोपेतः भवति चेदेव शुद्धः। अग्रिमः शब्दः अस्ति अम्बरीषः। अम्बरीषः प्रथमं यदुक्तमस्ति तत्र तालव्यषकारः अम्बरीषः। अनन्तरं यदुक्तमस्ति तत्र अम्बरीषः मूर्धन्यषकारोपेतः अस्ति। अत्र अनयोर्मध्ये अम्बरीष इति तालव्यषकारोपेतं रूपं किमर्थं वदन्ति इति चेत् गिरीश महेश वागीश इतिवत् इति चिन्तयन्ति केचन, किन्तु तत्र सर्वत्र ईश शब्दः अस्ति, किन्तु अत्र न ह्यत्र ईश शब्दः। अतः तालव्यस्य शकारस्य न प्रसक्तिः। अभि शब्दे धातोः ईशन् प्रत्ययः अरुडागमश्च निपातनात्, अतः अम्बरीषः इति रूपम्। अत्र मूर्धन्यः षकारः एव लेखनीयः, उच्चारणीयः अपि तथैव। किन्तु अस्मिन्नपि विषये बहवः प्रमाद्यन्ति, प्रमादं कुर्वन्ति, अम्बरीष इति तालव्यषकारं लिखन्ति। सः दोषः अपि अस्माभिः परिहरणीयः। सो एतावता अद्यतनं पाठं समापयामि। नमो नमः।